नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च सुष्ठनं विकटमेव च सप्तमं विघ्नराजं च धूमवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं विद्यार्थी लभते विद्यान् धुरार्थी लाडकटे धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिमम्। जपेत् गणपतिस्तोत्रं जगभिर्मासैः फलं लभेते संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम गणेशस्तोत्रम्। इति श्रीनारदपुराणे संकष्टनाशनं नाम गणेशस्तोत्रम्।